नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र अश्वती। आदौ प्रमुखाः वार्ताः। News headlines brought to you by Creamy, crunchy, Happy Peanut Butter, a healthy source of protein. केन्द्रीय गृहमन्त्री अमित शाह बस्तरं प्रति राष्ट्रस्य बृहत्तम मावोवादी प्रभवितकेन्द्रं दसरा उत्सवस्य भागतया गृहमन्त्री सन्दर्शनम् अकरोत्। मावोवादं विरुध्य प्रख्यापितात् अभियोगात् पश्चात् वर्तितं प्रथमं सन्दर्शनं भवति गृहमन्त्रिणः। समयेव बिहारे 62,000 कोटि रूप्यकाणां परियोजनायै प्रारम्भणमकरोत् प्रधानमन्त्री। पाक अधीन जम्मू कश्मीरे नतमस्तकः भूत्वा पाकिस्तानः मानव अधिकार उल्लङ्घनस्य ध्वंसनं परिशोधितुं जुडिशियल् आयोगः पाक अधीन जम्मू कश्मीरस्य अधिनियमस्य संशोधनं 90 दिनपरिधौ भविष्यति इति सूचना। न्यूनपक्ष विरुद्ध प्रक्रमेषु त्वरितनिर्देशः भविष्यति इति बाङ्ग्लादेशोपरि भारतम्। फाल्के पुरस्कारजेता मलयाळस्य चलनचित्र नट मोहनलालाय केरळ सर्वकारस्य समादरः। कार्यक्रमः सायं सेन्ट्रल् प्राङ्गणे। सांस्कृतिक चलनचित्रमण्डले वर्तित प्रमुखाः भागं वहिष्यन्ति। विद्यालय कलोत्सवे हमास अनुकूल मैम कार्यक्रमः कासरगोडस्थ कुम्बळ हायर सेकेंडरी विद्यालये अस्य भागतया प्रतिषेधं समभवत्। स्पर्धां स्थगनं कारयित्वा अध्यापकाः। शबरीशस्य सुवर्ण चोरण प्रेषण संबंधी घटनायाम् उन्निकृष्णन् पोट्टी इत्यस्य सुवर्णस्तर प्रदर्शनम् आन्ध्रदेशेऽपि प्रवर्तमिति वार्तांशः। पेन्दुर्ति अय्यप्पा मन्दिरे सुवर्णस्तरम् आनेतमिति देवस्वं विजिलेन्स् असूचयत्। अस्य भागतया महती धनसङ्ग्रहणं जातमिति वार्तांशः स्थिरीकृतः। वार्ताः विस्तरेण। उन्निकृष्णन् पोट्टी इत्यनेन समर्पित सुवर्णद्वारं बलवत् प्रकोष्ठे नास्ति। विशदांशसम्बन्धी घोषणां दत्त्वा देवस्वं तिरुवाभरणं पूर्व आयुक्तः 19-द्विसहस्रतमवर्षकाले न्यायालयं समर्पितुम् आवली सज्जिते काले अलम्भावं जातमिति आर्जी राधाकृष्णन् अपि अवोचत्। शबरीशस्य सुवर्णचोरण प्रेषण संबंधी घटना सुवर्णस्तरलेपनं ताम्रं न आसीदिति देवस्वम् अभिलेखांशाः सूचयन्ति। पञ्जिकायां महस्सरे अपि लिखितमस्ति यत् 99-90तमवर्षे शबरीशस्य सुवर्णस्तरं सुवर्णम् आच्छादितम् आसीत् इति। पुनः अपि कथने वाक्परिवर्तनमकरोत् उन्निकृष्णन् पोट्टी। सर्वकारः देवस्वं समिति सदस्याः एव अनेन अपराधपरिधौ साक्षात् समागतौ। घटनासम्बन्धी न्यायविचारणा पञ्जीकरणं क्राइमब्राञ्च विभागाय भवेत् इत्यस्ति सूचना। सीबीआई परिशोधना अपेक्षिता इति घोषणां कृत्वा भाजपा पक्षात् अपि निवेदनं गतमस्ति। अन्तिमं वक्तुं प्रत्युत्तरवाणी नासीदित्यतः देवस्वं समिति अध्यक्षाय रोक्षमपि आगतः। शबरीशस्य सुवर्ण प्रेक्षणसम्बन्धि यद् प्रवर्तं प्रचलितं सर्वं प्रक्रमानुसारं पारदर्शकमासीदिति निवेदयत् देवस्वम् अध्यक्षः पी प्रशान्त्। समयेव पोट्टिं विस्तृतरीत्या प्रश्नकरणं करणीयमिति पन्तळं राजपरिवारसदस्याः निवेदयन्। यद्वा भवतु आरमुळ तिरुवाभरण आयोगस्य कार्यालयं प्रति VHP दलानां प्रतिषेधमपि प्रचलति स्म। ഒരു കാര്യം ചോദിക്കാനില്ല, നിങ്ങൾ ചോദിക്കുന്നതൊക്കെ കുഴപ്പമാണ്.
ഭാരതീയറുപ്യകം ഉപാധിം കൃത്വ രാഷ്ട്രാന്തര വിനിമയം സുദൃഢം कारयितुं निर्देशप्रक्रमाय RBI विभागः भारतीयरूप्यकाणां रेफरेन्स् रेट् निश्चितुं तथा नेपाळ भूटान श्रीलङ्का इत्यादि राष्ट्रेषु वसित भारतीयेभ्यः भारतीयरूप्यके एव ऋणदानम् अनुवदितुं कल्पितमस्ति। परियोजना इयम् इतर राष्ट्रे वसित भारतीयेभ्यः ऋणधनमिव भारतीयरूप्यकाणि अनुवदितुं वित्तकोशाय अनुमतिकरणमपि निदेशग्रहणे अन्तर्भवति। अन्ताराष्ट्र वाणिज्य करेन्सी इव इण्डियन् रूप्यकं सजीवं कर्तुं प्रयत्नाः प्रचलन्ति। प्रयत्नत्रयं लक्ष्यपूर्तये करदोति RBI गवर्नर् अवदत्। प्रधानतया भूटान् नेपाळ श्रीलङ्का राष्ट्रस्थेभ्यः भारतीयेभ्यः भारतीयनाणके ऋणदायन प्रक्रमाः प्रचलन्ति। कार्यसिद्धये अङ्गीकृत क्रयिकवित्तकोशेभ्यः निर्देशं प्रदास्यति भारतं प्रति वाणिज्यव्यवहाराय भवति भारतीयरूप्यकेषु ऋणदानं भविष्यति। रूपकाय अधिकारनिर्णायः च निश्चितम् अभवत्। The first proposal relates to permit 80 banks to lend in Indian rupees non-residents from 3 countries, Bhutan, Nepal and Sri Lanka, for cross-border trade transactions. Second, to establish transparent reference rates for currencies of India's major trading partners to facilitate rupee-based transactions. And third, permit wider use of SRVA balances by making them eligible for investments in corporate bonds and commercial papers also. समानं स्पेशल रूपी वोस्ट्रो अभिलेख्याभ्यः भारतीय कॉर्पोरेट बॉन्ड निक्षेपाय अनुमतिं प्रदास्यति। भारतीय वित्तकोशेषु प्रचलन् विदेश वित्तकोशानां भारतीय रूप्यक निक्षेपाः सन्ति स्पेशल रूपी वोस्ट्रो अभिलेखः नामेन उद्दिश्यति। भारते अविरतं रूप्यकाणां विनिमये व्यवहारे च स्थिरता अनुवर्तितयन् साहचर्ये अस्ति। रूप्यकाणां मूल्यवर्धनाय भारतीय रक्षणकोशं प्रयत्नं करोति। वार्तादलं जनम्। वार्ता संस्कृतम् अत्र सम्पद्यते। अग्रिमवार्ता संस्कृतं परश्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनम् TV.com सन्दृश्यतां। शुभं भूयात्।